श्री गोमात्रे नमः। अद्य वासरः पञ्चाङ्गम्। आङ्ग्लेयसंवत्सरप्रकारेण मे मासे आदिवासरे 31 दिनाङ्कः 2026तमे वर्षे सनातनपञ्चाङ्गप्रकारेण श्री पराभवनामसंवत्सरे उत्तरायणे ग्रीष्मऋतु अधिकज्येष्ठमासे शुक्लपक्षे भौमवासरे पौर्णिमातिथौ अनुराधानक्षत्रे अद्य सूर्यदेवस्य नामस्मरणमुत्तमं। तस्य देवस्य प्रीत्यर्थम् अहम् एकं श्लोकं पठामि। मित्ररविसूर्यभानुः खगपुष्णहिरण्यगर्भः मारीचि आदित्यसवितः अर्कभास्करः नमोऽस्तु ते। सर्वेषामपि शिवानुग्रहप्राप्तिरस्तु। शुभमस्तु। तदास्तु।